श्रीबुधस्तोत्रम्। नमो बुधाय विज्ञाय सोमपुत्राय ते नमः। रोहिणीगर्भसम्भूता कुङ्कुमच्छविभूषिता सोमप्रियसुतानेकशास्त्रपारगवित्तमा रौहिणेय नमस्तेस्तु निशाकामुकसूनवे। पीतवस्त्रपरिधाना स्वर्णतेजो विराजिता सुवर्णमालाभरणा स्वर्णदानकरप्रिया। नमो प्रतिमरूपाय रूपाणां प्रियकारिणे विष्णुभक्तिमते तुभ्यं चेन्दुराजप्रियङ्करा। सिंहासनस्थो वरदः कर्णिकारसमद्युतिः खड्गचर्मगदापाणिः सौम्यो वोस्तु सुखप्रदः। स्थिरासनो महाकायः सर्वकर्मावबोधकः विष्णुप्रियो विष्णुरूपो महारूपो ग्रहेश्वरः। बुधाय विष्णुभक्ताय महारूपधराय च सोमात्मजस्वरूपाय पीतवस्त्रप्रियाय च अग्रवेदी दीर्घश्मश्रुर्हेमाङ्गः कुङ्कुमच्छविः सर्वज्ञः सर्वदः सर्वः सर्वपूज्यो ग्रहेश्वरः। सत्यवादी खड्गहस्तो ग्रहपीडानिवारकः सृष्टिकर्तापहर्ता च सर्वकामफलप्रदः। एतानि बुधनामानि प्रातरुत्थाय यः पठेत् न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। इत्येतत् स्तोत्रमुत्थाय प्रभाते पठते नरः न तस्य पीडा बाधन्ते बुद्धिभाक्श्च भवेत् स्तुतिः। सर्वपापविनिर्मुक्तो विष्णुलोकं स गच्छति। बुधो बुद्धिप्रदाता च सोमपुत्रो महाद्युतिः। आदित्यस्य रथे तिष्ठन् स बुधः प्रियतां मम। इति श्रीबुधस्तोत्रम्।